फ्रांस देशे यदा अहं UGC माध्यमेन इंडो फ्रेंच कल्चरल एक्सचेंज प्रोग्राम इति अस्य योजना माध्यमेन या 1990तमे वर्षे तत् पेरिस् तस्य राजधानीं गतवान्। तदा बिब्लियोथेक् नेशनल अस्य राष्ट्रीय पुस्तकालये यः पाण्डुलिपि संग्रहः वर्तते सेक्शन तत्र प्रतिदिनं प्रायेण अहं तत्र एव अस्य प्रकाशनं काव्यशास्त्रस्य इतिहासेऽपि अस्य ग्रन्थस्य अवश्यमेव अत्यन्तमेव महनीयम् अवदानं स्यात्। तथापि पूर्णतया न प्राप्ता। केचित् अंशाः ये पश्चात् तत्र वर्तन्ते अद्यावधि न प्राप्ता। कथं साम्प्रतं भवद्भिः अनुग्रहीतोऽस्मि। महान् उपकारः। ग्रन्थमेवम् अमुं ग्रन्थम् अधीत्य चर्चाम् एतस्य विषये अवश्यं करिष्ये। धन्यवादाः, भूयो भूयो धन्यवादाः। अयं ग्रन्थः मया प्राप्तः। नमो नमः। सर्वेभ्यो नमः। महान् खलु अयं प्रमोदस्य अवसरः वर्तते यत् काव्यचन्द्रिका प्रकाशिता। काव्यचन्द्रिका नाम काव्यशास्त्रस्य अत्यन्तमेव उपादेयो महत्वपूर्णः एतावता परमदुर्लभश्च ग्रन्थः वर्तते, यस्य प्रकाशनम् आचार्य प्रवर हरिदत्त शर्मणा डॉक्टर रामकिशोर झा वर्येण च विहितम्। द्वाभ्यामपि विद्वद्भ्यां सम्पादकाभ्यां संस्कृतशास्त्रपरम्परायाः नितरां महत्वपूर्णा कृतिरियं प्रकाश्यताम् आनीता, सुसम्पाद्य प्राकाश्यं प्रापिता। विशेषतः आचार्य प्रवरस्य हरिदत्त शर्मणः अध्यवसायः धैर्यं ग्रन्थस्यास्य मातृकाणाम् उपलब्धये प्रयासः एतत् सर्वं सर्वथा अभिनन्द्यं वर्तते। तेषां ये सम्पर्काः निखिलेपि जगति नानादेशेषु वर्तन्ते, तेषां सम्यक् सकारात्मकम् उपयोगं विधाय तैः तिस्रः मातृकाः ग्रन्थस्यास्य प्राप्ताः। एका मातृका पेरिस् नगरात्, द्वे मातृके च इंग्लैंड देशात्। तैः यथा अधिगते तत्तु ऐतिह्यं, सा कथा तु ग्रन्थस्यास्य तेषां या भूमिका वर्तते तां परिशील्यैव ज्ञायेत, अथवा मया तैः साकं वार्ता विहिता। तस्याः वार्तायाः अपि ध्वन्यङ्कनं मम वक्तव्यानन्तरम् अत्रैव मया प्रस्तोष्यते। तां दर्शं श्रावं चापि ग्रन्थस्यास्य अधिगमस्य नितरां रुचिकरी कथा ज्ञायेत। काव्यचन्द्रिका इति काव्यशास्त्रस्य ग्रन्थः वर्तते। ग्रन्थस्यास्य प्रणेता वर्तते कविचन्द्रदत्तः। 17 शतकभवः कश्चन महाकविरयं वर्तते, तथैव महान् आचार्योऽपि वर्तते। अयं संस्कृत आचार्य परम्परायां नितरां प्रतिष्ठितस्य पारिजातहरणादि नाना काव्यानां प्रणेतुः कविकर्णपूरस्य आत्मजः वर्तते। कविकर्णपूरस्य ग्रन्थाः ज्ञायन्ते। अलङ्कारकौस्तुभः अलङ्कारशास्त्र परम्परायाम् अत्यन्तमेव प्रौढः ग्रन्थः तस्य वर्तते। गौडीय भक्ति संप्रदायान्तरवर्ती यद्विकसितं संस्कृत काव्यशास्त्रस्य किञ्चित् विशिष्टं प्रस्थानं, तस्य प्रामाणिकः आचार्यः कविकर्णपूरो वर्तते। तस्य अयं तनयः सोऽपि गौडीय भक्ति संप्रदाये भक्तिरसस्य यथा स्थापना कृता तद् अनुयायी प्रतीयते, किन्तु भक्तिरसस्य अस्मिन् ग्रन्थे तथा चर्चा न प्राप्यते। कविकर्णपूरेण
गोपीनां कृष्णं प्रति या रतिर्वर्तते सा रसाभासत्वेन भावाभासत्वेन ज्ञायमानापि असौ रसाभासः भावाभासः महारसायते इति सौन्दर्यशास्त्रं नवीनं तत्र प्रत्यपादि अलङ्कारकौस्तुभे आभासस्यापि स्वरूपं तेन नवीनतया तत्र निर्णीतम् तथा चिन्तनविशेषाः अत्र न परिस्फुरन्ति काव्यचन्द्रिकायां किन्तु भव्य उद्भावनाः नानाकाव्यकोटयः अनेन कविचन्द्रदत्तेन सर्वथा नवाचारपुरस्सरं नवचिन्तनपुरस्सरं नवीनतैव उपस्थापिता इति सप्तदशे शतके कश्चन तथा अभ्युदयः काव्यशास्त्रस्य जायते यः सर्वथा स्पृहणीयो वर्तते विचारणीयोऽपि वर्तते मया समग्रस्य काव्यशास्त्रस्य संस्कृतकाव्यशास्त्रस्य च ऐतिह्यं पञ्चसु अवस्थासु व्यवस्थाप्यते भारतीयायाः शास्त्रपरम्परायाः एव समग्रः इतिहासः मया एतासु पञ्चसु अवस्थासु व्यवस्थाप्यते तथैव संस्कृतकाव्यशास्त्रस्य भारतीयकाव्यशास्त्रस्यापि इतिहासो मया पञ्चावस्थासु निर्णीयते प्रथमा या अवस्था वर्तते आवैदिककालात् 500 ख्रिस्तपूर्वं यावत् द्वितीया या अवस्था वर्तते ख्रिस्तपूर्वं विक्रमपूर्वं 500 वर्षाणि प्राग् आरब्धा तृतीयशतकं यावत् सा अवस्था प्रायशः 800 वर्षेषु सा प्रचलति तत्र नाट्यशास्त्रं प्रणीतं काव्यशास्त्रस्यापि महान् उत्कर्षः सञ्जातः तृतीया या अवस्था वर्तते सा तृतीयशतकात् दशमं शतकं यावत् शिखराः नाना उन्मीलिताः काव्यशास्त्रस्य महान्तो आचार्याः एतेषु प्रायशः 700 वर्षेषु प्रादुर्भूताः चतुर्थी या अवस्था वर्तते दशमशतकात् एकादशशतकात् वा अष्टादशशतकं यावत् तत्रापि नाना सम्प्रदायाः काव्यशास्त्रस्य नाना प्रस्थानानि विकासं प्रपेदिरे एतस्यां चतुर्थदशायामेव अयं कवि चन्द्रदत्तः प्रादुर्भूतः अस्य अयं ग्रन्थः मम करतलयोर्विलसति कविचन्द्रदत्तस्य काव्यचन्द्रिका कश्चन महान् संस्कृतकाव्यशास्त्राकाशे पूर्णचन्द्र इव अयं प्रकाशते कविचन्द्रदत्तः तस्यैव इयं काव्यचन्द्रिका वर्तते एतावता अविज्ञातः एतावता नितरां दुर्लभः अयं ग्रन्थः आसीत् विदेशेषु वैदेशिकग्रन्थागारेषु सीदति स्म कोणेषु क्वचित् सीदन्ति स्म मातृकाः अस्य ग्रन्थस्य भारते अस्य ग्रन्थस्य क्वापि मातृका वर्तते वा न वा इति न ज्ञायते न्यू कैटलॉगस् कैटलगोरम् इति यः सूचीग्रन्थः वर्तते तत्रापि विशिष्य कापि सूचना एतस्य ग्रन्थस्य विषये भारते कुत्र प्राप्यते इति न प्राप्यते किन्तु पेरिस् नगरे इंग्लैंड देशे च मातृकात्रयं यत् प्राप्तं हरिदत्तशर्मणा तदनुसृत्य ग्रन्थस्यास्य उद्धारः कृतः नितरां महत्वपूर्णः पदक्षेपः स्पृहणीयः पदक्षेपः अनेन विदुषा हरिदत्तशर्मणा विहितः तत्र रामकिशोर झा वर्यस्य यत् साहाय्यं प्राप्तं तद्विना तु एतत् कार्यस्य सिद्धिरेव न भविष्यति यतोहि तिस्रोऽपि मातृका प्राचीन बङ्गलिप्यां वर्तते अयं च पंडितः रामकिशोर झा वर्यः सम्प्रति केन्द्रीय संस्कृत विश्वविद्यालयः इति ज्ञायमानस्य राष्ट्रीय संस्कृत संस्थानस्य श्री गंगानाथ झा परिसरे पाण्डुलिपि विशेषज्ञः तत्रत्य पाण्डुलिपि ग्रन्थागारस्य अध्यक्षः आसीत् महान् अनेन श्रमः कृतः तत्रापि पाण्डुलिपीनां सूचीकरणे निबन्धने सूचीपत्र निर्माणे पाण्डुलिपि विशेषज्ञो अयं वर्तते नानालिपीनां ज्ञातापि वर्तते पूर्वमपि अनेन काश्चन मातृकाः सम्पादिताः अस्य पाण्डुलिपि विज्ञानवैशारद्यं वर्तते एतस्य
वैशारद्यस्य उपयोगः हरिदत्तशर्मणा सम्यगत्र प्राप्तः। उभाभ्यामपि विद्वद्भ्यां ग्रन्थोऽयं सुसम्पाद्य प्रकाशितः, किन्तु अत्र 16 प्रकाशाः अस्यां चन्द्रिकायां काव्यचन्द्रिकायां वा आसन्, सर्वे नैव प्राप्ताः। अस्यां काव्यचन्द्रिकायां 12 प्रकाशपर्यन्तमेव अंशः प्राप्तः। सोऽपि सर्वासु मात्रिकासु 12 प्रकाशपर्यन्तः अंशः न प्राप्यते। एकस्यां मात्रिकायां प्रायशः सर्वे प्रकाशाः उपलब्धाः, अन्यासु मात्रिकासु क्वचित् 8 प्रकाशपर्यन्तमेव ग्रन्थः त्रुट्यति इति। किन्तु तिस्रोऽपि मात्रिकाः सम्यक् अधीत्य पाठान् परामृश्य पाठान्तर विचार पुरस्सरं ग्रन्थस्यास्य प्रकाशनं समीक्षित पाठ संस्करणं निर्माय विहितम् इति संस्कृतशास्त्र परम्परायाम् अतिमहदवदानं द्वाभ्यामपि विद्वद्भ्याम् एताभ्यां विहितम्। प्रथमः प्रकाशः अत्र काव्यलक्षणं, द्वितीयः प्रकाशः छन्दोविवेचनं, तृतीयः प्रकाशः शब्दशक्ति निरूपणं वर्तते, चतुर्थः प्रकाशः रसनिरूपणम् अधिकरोति, पंचमः प्रकाशः अत्र भावान् नायक नायिका भेदांश्च विषयीकुरुते, षष्ठः प्रकाशः रसभेदान् विषयीकरोति, सप्तमः प्रकाशः रसाभास निरूपणम् आश्रित्य प्रवर्तते, अष्टमे प्रकाशे काव्यभेदाः विमृष्टाः, नवमे प्रकाशे प्रमाण प्रमेय विवेचनं विहितम्। काव्यशास्त्र ग्रन्थेषु कुत्रापि एतादृशः प्रमाण प्रमेय विमर्शः न विहितः। अनेन आचार्येण न्यायशास्त्र सम्मतं प्रमाण प्रमेय विवेचनं विहितम्। एतस्य काव्यशास्त्रे कथम् उपादेयता वरीवर्ति इत्यपि अनेन विचारः विहितः। दशमे प्रकाशे रीतयः निरूपिताः, एकादशे प्रकाशे गुणाः विचारिताः, द्वादशे प्रकाशे शब्दालङ्कार निरूपणं प्रारब्धम्, अर्थालङ्कार निरूपणम् अन्ये च ये विषयाः आत्रयोदश प्रकाशात् 16 प्रकाशं यावत् अभूवन् ते सर्वे इदानीं कालकवलिताः इति प्रतीयन्ते। यदि संस्कृतशास्त्र परम्परायाः भाग्योदयः तथा स्यात् तर्हि यः अप्राप्तः अंशः वर्तते ग्रन्थस्यास्य सोऽपि कदाचित् उपलभ्येत। तेन ग्रन्थोऽयं परवर्ती यद्यपि वर्तते, किन्तु नावीन्यम् अनेकत्र अत्र स्फुटति। नवीनाः विचाराः वर्तन्ते, यद्यपि आदण्डिनः आमम्मटात् बहवः पुरातनाः आचार्याः चिरन्तनाः आचार्याः अनेन ग्रन्थकारेण परामृष्टाः, तेषां कारिकाः उद्धृताः, क्वचित् क्वचित् तु स्वलक्षणानि शब्दान्तर पुरस्सरं तेषामेव प्रायशः स्वीकृतानि, किन्तु प्रस्थानं पुनर्व्यवस्थापयति, नवीनान् विचारान् प्रस्तौति, नवीनाः कोटिः निर्माति इति ग्रन्थोऽयं काव्यशास्त्रस्य जिज्ञासुभिः काव्यशास्त्रस्य अध्येतृभिः अवश्यम् अध्येतव्यः। ये ग्रन्थस्यास्य विशेषाः केचन सन्ति, तान् संक्षेपेण विचारयामि। अस्मिन् संस्करणे प्रकाशिते मुद्रिते पुस्तके फिलियोजा महोदयानां सुचिन्तिता भूमिका वर्तते। एतस्यां भूमिकायां तैः ऐतिह्यं यत् प्रदत्तं, कथं भारतात् मातृकाः पेरिस नगरं गताः, नैव चोरिताः, किन्तु कश्चन फ्रांस देशवासी ख्रिस्तमतानुयायी मिशनरी वा जीन पोन्स महोदयः चन्द्रनगरे वङ्गप्रान्ते प्रायशः 10 वर्षाणि उवास।
विंशत्युत्तरसप्तशतं वर्षादारभ्य 30-सप्तशतं वर्षं यावत् असौ तत्र निवसति स्म। तेन भव्या मातृकाः प्रतिलिपिद्वारेण निर्मापिताः। काश्चन मातृकाः तेन क्रीताः। प्रायशः 200 मातृकाः तेन यदा असौ स्थानान्तरितः दक्षिणे प्रान्ते दक्षिणेषु प्रेषितः तत्र चर्च सेवां करोतु इति अभिप्रायेण तदा ताः मातृकाः अनेन स्वदेशं प्रति प्रेषिताः। तासां मातृकाणां सङ्कलने पेरिस नगरे असौ ग्रन्थः व्यराजत। तैः सम्यक् सुरक्षितः। तेषां या नैपुणी वर्तते फ्रेंच देशीय जनानां इंग्लैंड देशीय जनानां मातृका कथं संरक्षणीयाः इति विज्ञानं तैः अत्यन्तमेव समीचीनतया ताः मातृकाः रक्षिताः। किन्तु तथा विद्वांसः इदानीं विदेशेष्वपि न सन्ति। ये ग्रन्थाः तत्र क्वचित् ग्रन्थागारेषु पाण्डुलिपि संग्रहालयेषु स्थापिताः तान् सर्वान् ग्रन्थान् परिचीय विशेषः कश्चन यदि ग्रन्थः अत्यन्तं महत्त्वपूर्णः अविज्ञातः तिष्ठति तस्य सम्पादने तथा परिश्रमं ते कुर्युः। एतादृशाः विद्वांसः इदानीं तत्रापि दुर्लभाः सन्ति केचन अधीयन्ते परिश्रममपि कुर्वन्ति क्वचित् मातृकाणाम् उद्धारमपि कुर्वन्ति। किन्तु तथापि ग्रन्थस्यास्य मातृकाः उपेक्षिताः अविज्ञाताः तिष्ठन्ति। सूचीपत्रे नामानि सन्ति किन्तु कः अवलोकयति? सूचीपत्राणाम् अध्ययनं सर्वे न कुर्वन्ति। हरिदत्तशर्मणा तत्र गत्वा सूचीपत्र परामर्शं कृतं। सूचीपत्राणि परामृष्टानि तत्र तेषां दृष्टिः निपपात। सूचीपत्रे फ्रांस नगरस्य तस्मिन् शोधसंस्थाने विस्तरेण मया न परिचयः प्रदीयते। तेषामेव मुखारविन्दात् श्रोष्यामः परस्तात्। किन्तु ग्रन्थस्यास्य परिचयः अवश्यं मया देयः। ग्रन्थकारस्यापि परिचयो मया देयः। 17 शताब्द्याः प्रथमदशके लब्धजनुः वर्तते कविचन्द्रदत्तः। एतत् या भूमिका सुचिन्तिता भूमिका रामकिशोरझा वर्यस्य वर्तते संस्कृतभाषोपनिबद्धा सा अध्येतव्या वर्तते। महानयं विद्वान् वर्तते रामकिशोरझा वर्यः। तेन पूर्वं श्री लक्ष्मणमाणिक्यदेव विरचितस्य विख्यातविजय इति नाटकस्य सम्पादनं विहितं। 2500-तमे वर्षे तस्य सम्पादिता इयं मातृका प्रकाश्यतां गता वर्तते। राष्ट्रीय संस्कृत संस्थानस्य गंगानाथ झा परिसरात् प्रकाशिता। तत्र कः सम्बन्धः? विख्यात विजय नाटक कर्तुः भलुवा ग्राम वास्तव्यस्य 17 शताब्द्यां प्रादुर्भूतस्य श्री लक्ष्मणमाणिक्यदेवस्य वर्तते। अनेन ग्रन्थकारेण उभयोः अभिजनः समानः वर्तते, जन्मभूः समाना वर्तते उभयोः इति असौ तत्र सूचयति। अयमपि कविचन्द्रदत्तः 24 परगणान्तर्गत 24 परगणा तत्र हाली सह परगणायां गंगातटवर्ती वेद्यवाटी निक्षा दीर्घांक नाम्ने नगरे असौ जनिं प्राप्तवान्। मातृकाः तिस्रोऽपि हरिदत्तशर्मभिः प्राप्ताः रामकिशोरझा वर्येण सम्यक् अधीताः। उभाभ्यामपि विद्वद्भ्याम् अनन्तरं च लिप्यन्तरितस्य देवनागर्यां लिप्यन्तरितस्य ग्रन्थस्य युगपदध्ययनं विहितं। तस्य सुपरिणामः अयं वर्तते। प्रकाशितरूपेण ग्रन्थः अस्माकं करतले वरीवर्ति। विशिष्य ग्रन्थस्य संक्षिप्य मया परिचयः अत्र प्रदीयते। रामकिशोरझा वर्येण या विस्तृता च भूमिका अत्र संयोजिता वर्तते तत्र कवेः कर्णपूरस्यापि विस्तरेण परिचयः तैः प्रदत्तः। शोधकर्तॄणां या भूमिका वर्तते सिल्वाइन फिलियोजा महोदयानां रामकिशोरझा वर्यस्य हरिदत्तशर्मणां च इति भूमिकात्रयं राराजते अस्मिन् ग्रन्थे। तद्भूमिकात्रयं शोधकर्तॄणां कृते काव्यशास्त्रस्य अध्येतॄणां कृते अत्यन्तमेव
महत्वपूर्णं वर्तते कविचन्द्रस्य ये ग्रन्थाः ज्ञायन्ते तेषामपि परिचयः रामकिशोर झा वर्येण अत्र भूमिकायां प्रदत्तः। काव्यचन्द्रिका अलङ्कारग्रन्थः अत्र अस्य वर्तते। मम करतले अयं तिष्ठत्येव। चिकित्सा रत्नावली, धातुचन्द्रिका, धातुसाधना रत्नावली काव्य इति धातुचन्द्रिका धातुसाधना इति व्याकरणग्रन्थौ एतस्य वर्तेते। रत्नावली काव्यं काव्यग्रन्थः रामचन्द्रचम्पूः चम्पूकाव्यग्रन्थः अनेन प्रणीतः। अस्याः चम्प्वाः नानापद्यानि काव्यचन्द्रिकायाम् अनेन उद्धृतानि सन्ति। वैयाकरणावली इति व्याकरणग्रन्थः, प्रज्ञाकाव्यम् इति पुनः काव्य इति काव्यं, शान्तिचन्द्रिका इति निर्वेदकाव्यग्रन्थः एतस्य वर्तते। शान्तिचन्द्रिकायाः अपि पद्यं क्वचित् क्वचित् अनेन उदाहरणेषु प्रदत्तं वर्तते। सारलहरी इति पुनः व्याकरणग्रन्थः, स्तवावली इति स्तोत्रकाव्यम् इति संक्षेपेण कविचन्द्रस्य चत्वारः व्याकरणग्रन्थाः सन्ति। तिस्रः त्रयः काव्यग्रन्थाः सन्ति। चिकित्साग्रन्थो वर्तते इति स्तोत्रकाव्यमपि वर्तते इति महान् रचनासंसारः कविचन्द्रस्य वर्तते। सर्वे ग्रन्थाः अस्य नैव प्राप्यन्ते इति महान् खेदस्य विषयः वर्तते। किन्तु काव्यचन्द्रिका प्राप्ता इत्येव अनेन हरिदत्तशर्मणाम् अध्यवसायेन मोदामहे। अत्र प्रथमे प्रकाशे काव्यलक्षणे रसभावान्वितं काव्यं भवेत् पद्यकदम्बकं धर्मार्थकाममोक्षाणां साधनं तत्सचेतसाम् इति लक्षणम्। असाधारण धर्मवचनं लक्षणम् इति प्रतिश्रुत्य लक्षणम् अनेन विहितम्। अनन्तरं च लक्षणविचारः कृतः। तत्रापि धर्मार्थकाममोक्षाणां साधनम् इति पदं योजितं। भामहेनापि धर्मार्थकाममोक्षाणां प्राप्तिः काव्येन सुखादल्पधियामपि भवेदिति काव्यालङ्कारे प्रत्यपादि। किन्तु अत्र मुक्तिः का नाम इति दुःखस्य आत्यन्तिकी निवृत्तिः मुक्तिः। अत्र मुद्रणदोषः वर्तते, निवृत्तिः इति मुद्रितम्। दुःखस्य आत्यन्तिकी निवृत्तिः मुक्तिः इति अनेन परिभाषितम्। अनन्तरं च स्वसमानाधिकरण दुःखप्रागभावा समानकालीन दुःखध्वंसो मोक्षः इति नव्यन्यायसरणिमादाय मोक्षलक्षणं परिष्कृतम् अनेन कविचन्द्रेण। पूर्वेषाम् अनूचानानां लक्षणान्यपि उद्धृतानि। तानि आश्रित्य विचारः कृतः। मम्मटस्यापि लक्षणम् अत्र उद्धृतं, तददोषौ शब्दार्थौ इत्यादिकं। काव्यप्रकाशः अनेन सम्यक् अधीतः, ततः बहु गृहीतमपि। काव्यादर्शः दण्डिनः अधीतः, अन्येपि ग्रन्थाः अनेन सम्यक् अधीताः। अनन्तरं च किं नाम पदं, यतोहि पदकदम्बकम् इति तत्र लक्षणेन योजितं। पद्यकदम्बकं क्वचित् अनवधानवशात् मया पठितं, किन्तु पदकदम्बकम् इति वर्तते। पदकदम्बकं यदि वर्तते काव्यं, तर्हि पदस्य स्वरूपं प्रतिपादनीयम्। प्रथमे प्रकाशे पदस्यापि स्वरूपम् अनेन प्रतिपादितं। द्वितीये प्रकाशे भाषाविचारः सम्यक् कृतः। संस्कृतभाषा, प्राकृतभाषा, देशी भाषा इति नैकविधा भाषा प्रतिपादिता। काव्यविधानां काव्यभेदानां विचारः कृतः। अनन्तरं च छन्दोनिरूपणम् अस्मिन् प्रकाशे यथा विहितं तत्र नवीनता अनेकत्र दृश्यते। कानिचित् छन्दांसि नवीनानि सन्ति। गणनिरूपणमपि तत्र अनेन यद् विहितं तदपि अवधेयं वर्तते। मनौ मित्रगणौ ज्ञेयौ
भयौ भृत्यगणौ विदुः उदासीनौ च तद्गणौ रसौ शत्रुगणौ स्मृतौ। एतादृशः विचारः गण निरूपणे परवर्ती विचारः अयं वर्तते। भर्तादिषु नैव प्राप्यते, पिङ्गलादिषु कदाचित् न प्राप्येत, किन्तु गणेषु के गणाः कौ गणौ मित्रगणौ वर्तेते, कौ गणौ भृत्यगणौ वर्तेते। एतेषां प्रयोगेण शुभाशुभ विचारः अनेन क्रियते। काव्यस्यादौ मित्रगणो यदि स्यात् सुखसम्पदः, मित्रगणः काव्यस्य आदौ नियोज्य मगणः नगणश्च। क्वचित् क्वचित् तु नगणस्य समावेशः काव्य पद्यस्य आरम्भे यदि भवति तदा अशुभं भवति इत्यपि विचारः प्राप्यते। अतएव मम दृष्ट्या एतेषां विचाराणां किमपि तथा महत्त्वं न वर्तते। प्रसाद महाकविना कामायनी नगणेन प्रारब्धः, अतएव अशुभस्तस्य सञ्जातः इति अत्यन्तमेव मूर्खतापूर्ण विचारः। किन्तु हिंदी भाषायाः साहित्यस्य महान् कश्चन आचार्यः वर्तते, तेन प्रस्तावितः। अतएव एते नाना विचाराः सन्ति। प्रतिभा तान् अतिक्रामति। प्रतिभा स्वयं स्वकीयं पन्थानं चिनोति, आविष्करोति। तत्र एतादृशाः शुभाः शुभ विचाराः नैव प्रभवन्ति। को नाम आचार्यः प्रसादस्य जन्म मरण निश्चये नगण प्रयोगेण असौ अल्पायुष्कः सञ्जातः इति एतस्य कथनमेव नितराम् असमीचीनम्, अविवेकदोषोपहतं वर्तते। किन्तु शास्त्राणि सन्ति, विचारः विधीयते। किन्तु अत्र यः विचारः कृतः तत्र किञ्चित् नवीनता वर्तते। और मात्रा छन्दस्सु कथं गणनिर्धारणं भवति, कथं चतुष्कलगणाः भवन्ति इति अनेन गाथाछन्दविचारेऽपि विस्तरेण प्रत्यपादि। गाथायाः आर्यायाश्च विचारः समीचीनः वर्तते। वेद्य कविचन्द्रस्य अनेकत्र फणिराजेण छन्दांसि एतानि कीर्तितानि इति लिखितं। मया कस्मिंश्चित् वक्तव्ये शेषनागस्य फणाधीशस्य फणिराजस्य वा छन्दशास्त्रेण कः सम्बन्धः इति विचारः कृतः। इयं परम्परा वर्तते यत् शेषः महाज्ञानी वर्तते, सरस्वती स्वरूपः वर्तते। छन्दशास्त्रं व्याकरणशास्त्रं च तस्य एतयोः शास्त्रयोः प्रवर्तकः असौ आचार्यो वर्तते। फणिराजः इति शेषनागः अत्र प्रमाणभूतः अस्मिन्। अनुकूला इति छन्दः अत्र अनेन विचारितम्। मया अन्यत्र अनुकूला इति छन्दो न दृष्टम्। भ त न गणा भ त न गगाश्चेत् स्यादनुकूला भत न गाश्चेत् इति लक्षणं दत्तम्। अन्यानि छन्दांसि विज्ञातानि सन्ति, लक्षणं नवीनपद्धत्या तेषां विहितम् इति अत्र विशेषः। तृतीये प्रकाशे मम्मटस्य कारिका उद्धृता, शब्दशक्ति विचारः कृतः, लक्षणाया भेदः प्रतिपादितः। मम्मटेन षड्भेदाः प्रतिपादिताः, अनेन षोडशभेदाः प्रतिपादिताः। लक्षणाया विचारे अनेकत्र नवीनता वर्तते, सा अवश्यम् अध्येतव्या। ये लक्षणाया अध्ययनं कर्तुं वाञ्छन्ति, लक्षणायाः ज्ञानं विशिष्य ये वाञ्छन्ति, ते अस्य षोडशदा लक्षणा अनेन कथं व्यवस्थापिता तैः तस्य परिशीलनं करणीयम्। अनन्तरं तु केवलं फललक्षणाया वर्तते तस्या षोडशभेदाः कृता, अनन्तरं च प्रयोजनवती या लक्षणा वर्तते तस्या 12 प्रकाराः कृताः इति भूयांसो भेदाः लक्षणायाः अनेन विहिताः। व्यञ्जनाया लक्षणं मम्मटस्यैव प्रायशः अनेन स्वीकृतं। विरतासु यया अर्थो अन्यो बोध्यते व्यञ्जना हि सा इति मम्मटमनुसृत्य उक्तं। किन्तु भर्तृहरेः काव्यपदीयं यथा मम्मटः उद्धरति तथैव अयमपि उद्धरति। आर्थी शाब्दी व्यञ्जनयोः प्रतिपादने वक्तृबोद्धव्य
वाक्यानाम् अन्य सन्निधिवाच्ययोः इति मम्मटम् उद्धरति, किन्तु शब्दान्तर परिवर्तन पुरस्सरं प्रायशः प्रस्तौति। अनेकत्र स्वकीयानि सोपज्ञानि अत्यन्तं रमणीयानि पद्यानि अनेन कविचन्द्रदत्तेन उद्धृतानि। लक्षणायाः व्यञ्जनायाः उदाहरणे तत्र संयोगो विप्रयोगश्चेति ये 14 हेतवः भर्तृहरिणा प्रतिपादिताः, तत्र एतत् सोपज्ञं पद्यम् अनेन उद्धृतं। क्वचित् संकेतेनापि व्यञ्जना भवति, हस्तादिचेष्टाभिः व्यञ्जना भवति इति एतावन् वक्षो मात्रा इति इत्यादिकं पद्यं किमपि मम्मटेन प्रस्तुतं, तद् अनुसृत्य एतावत् स्तनमण्डलेन करिता प्रोत्फुल्ल नेत्रोत्पला लावण्यावली लालिता सुललिता मल्ली लसत् कुन्तला स्मारस्फार विकार सार लहरी स्मेरा ननाम्भोरुहा रम्या कापि विलोकिता सुकृतिनः कस्याङ्गने प्राङ्गणा। क्वचित् मुद्रणदोषः वर्तते, किन्तु पद्यरचना साधीयसी वर्तते एतस्य कविचन्द्रदत्तस्य। अस्मिन्नेव प्रकाशे विदेहपर्युदासस्य च स्वरूपं यथा निरूपितं तदपि विचारणीयं वर्तते। क्वचित् पूर्वेषां कवीनां छायाः स्वीकृत्य नवीनं पद्यं निर्माति अयम्। ऊर्णिच्चरणिप्पन्दा विसिणीपत्तम्मि रेहैवला निम्मळ मर्ग भागण परिठ्यः शंख सुक्तिव्व इति मम्मटेन गाः सप्तसई गाथा उद्धृता वर्तते स्वकीये शब्दशक्ति विचारे। तां गाथामाश्रित्य उल्लसदमलतमाले मिलदलिमाले स्थले चिरमालोलः तन्विपश्यसि पुरुतोऽयं पिबति सुतोऽयं शुकः सायम् इति सुतरां नितरां रमणीयं पद्यं विरचितमनेन। तत्र शुकस्य निश्चलत्वेन निर्जनत्वं व्यज्यते इति व्यङ्ग्यार्थस्य श्रृङ्खला कथं निर्मीयते इति मम्मट भट्टेन यथा प्रतिपादि तथैव अनेनापि अत्र सङ्केतितं। किन्तु कविर्वर्तते मम्मट भट्टस्तु तथा कविर्नास्ति, अयं सुकविरपि वर्तते, तथैव चिन्तकोऽपि वर्तते, आचार्योऽपि वर्तते। क्वचित् लक्षणेषु नूतनता अस्य राराजते। चतुर्थे प्रकाशे रसनिरूपणं कृतम्। अलौकिकः सचित्तानां चित्ताह्लादचमत्कृतिः। अत्र चित्ताह्लादचमत्कृतिः इति शुद्धं मुद्रणं करणीयम् आसीत्। तत्र हलन्त्यं योजितं तकारानन्तरं चित्ताह्लादचमत्कृतिः रसोरत्यादिकस्थायी विभावादि विभावितः इति रसलक्षणम् अनेन प्रदत्तं वर्तते। तत्र अलौकिकः रसः इति अलौकिकविशेषणं योजितं, सचित्तानां चित्ताह्लादचमत्कृतिः रसः वर्तते इति किमपि निरूपणे वैशिष्ट्यं विराजते। साधारणीकरणनिरूपणम् अनेन विहितम्। नटेन नर्तकेन वा रसास्वादो नैव विधीयते इति एतस्य मतं वर्तते। काव्यामृतरसास्वादो नटस्यापि न निवार्यते इति पूर्वेषाम् आचार्याणां मतं वर्तते। अभिनवगुप्तोऽपि एतदेव अभिप्रैति। तेन नटस्यापि परमपुरुषार्थलाभः, असौ अपि चमत्कारं रसं च रसपदवीं च अनुभूय मुक्तो भवति इति अभिनवगुप्तपादाचार्याः आमनन्ति। किन्तु एतस्य कविचन्द्रदत्तस्य तत्र मतभेदो दृश्यते। अनन्तरं च पंचमे प्रकाशे भावनिरूपणम् अनेन विस्तरेण विहितं। विशिष्य विचारि भावानां यथा वर्णनं कृतं, तत्र निर्वेदस्य अर्थः अनेन विशदीकृतः। निर्वेदः स्वापमाननम् इति तत्र अस्य एतादृशी मतिर्वर्तते। प्रायशः निर्वेदस्य स्वरूपम् एतादृशं न प्रत्यपादि आचार्यैः,
किन्तु शांति चंद्रिका इति काव्यम् अनेन निर्वेदपरकं निर्मितम् अभवत्। वैद्य कविचन्द्रेण तस्याः शान्तिचन्द्रिकायाः पद्यम् अत्यन्तमेव विषाद व्यञ्जकं पद्यम् असौ उद्धरति। नाराधितं गुरुपदं शिवदं कदापि कृष्णाङ्घ्रिपद्मम् अमलं परिशीलितं वा सङ्गः सतां क्षणमकारि मयाथवात्र मज्जन्म केवलमिदं जननीरुजार्थम् इति निर्विण्णः कविः अत्र मार्मिकतया स्वाभिप्रायं प्रकटीकरोति। ये पूर्ववर्तिनः ये आचार्याः अत्र स्मृताः उद्धृताः तेषु सङ्गीतरत्नाकरकारः शार्ङ्गदेवोऽपि अनेन उद्धृतः इति महान् विशेषः वर्तते। यतोहि शार्ङ्गदेवः नाट्यशास्त्रं विचारयति, रसविचारमपि करोति, सृष्टिविचारमपि करोति, नृत्यं सङ्गीतं च सर्वं निरूपयति। अत्यन्तमेव महनीयः आचार्यः शास्त्रपरम्परायाः असौ सङ्गीतरत्नाकरकारः शार्ङ्गदेवः वर्तते। अस्मिन्नेव प्रकाशे दशरूपकस्य धनञ्जय विहितस्य बहुशः उद्धरणानि अनेन प्रदत्तानि। नायक नायिका विचारे प्रायशः क्वचित् धनञ्जयस्य अनुसरणं कृतं, नायिकानां भेदोपभेद निरूपणे क्वचित् परवर्तिनः आचार्याः अनुसृताः, स्वाभिमताः अपि नवीनाः भेदाः अत्र प्रतिपादिताः। तेषां लक्षणेऽपि क्वचित् क्वचित् स्व अभिप्रायाः नवीनाः अत्र अनेन निवेशिताः सन्ति इति कविचन्द्रस्य अवदाने या मौलिकता वर्तते सा अस्माभिः ज्ञेया। विशिष्य कानिचित् उदाहरणानि अत्यन्तमेव विरलानि अनेन संरक्षितानि। हनुमन्नाटकस्य पद्यं वर्तते, हारोऽपि नारोपितः कण्ठे प्रिया विश्लेषभीरुणा इदानीं भुजयोरन्तरे जाताः पर्वताः सागराः द्रुमाः इति पाठः मया स्मर्यते। अत्र यः पाठः अनेन प्रदत्तः वर्तते प्रोषितभर्तृकायाः लक्षणे हारो नारोपितः कण्ठे मया विश्लेषभीरुणा इदानीम् आवयोर्मध्ये सरित्सागरभूधरः। अयमपि रमणीयः पाठः वर्तते, किन्तु मूलतया हनुमन्नाटके पद्यमिदं प्राप्यते। बहुभ्यो नाटकेभ्यः काव्येभ्यश्च अन्येषाम् उदाहरणानि दत्तानि, स्वोपज्ञान्यपि उदाहरणानि कविना ग्रन्थकारेण दत्तानि। विशिष्य अस्मिन् प्रकाशे नायिकानाम् अनुरागेङ्गितानि कथं भवन्ति इति कामशास्त्रसम्मतः विषयः विस्तरेण अनेन प्रतिपादितः। तत्तु रमणीयः विषयः वर्तते, पठित्वैव आनन्दः अनुभूयेत। विलोचनपथं नेतुर्न गच्छत्यनलङ्कृता बाहुमूलं स्तनौ केशान् दर्शयेच्छद्मना क्वचित् विश्वमित्यस्य मित्रेषु बहुमानं करोति च यत्किञ्चिदपि संवीक्ष्य कुरुते हसितं मृषा दृष्ट्वा कान्तेन वर्त्मान्ते गूत्कारं कुरुते मुखं समाच्छाद्य च सा नारी निविस्खलनबन्धने कर्णकण्डूयनं तद्वत् कबरी मोक्षबन्धने जृम्भते स्फोटयत्यङ्गं बालमाशिष्य चुम्बति। वात्स्यायनम् अनुसृत्य कामसूत्रानुसारेण नायिकानां याः चेष्टा भवन्ति पूर्वराग प्रकरणे तासां चेष्टानां निरूपणं कृतं। षष्ठे प्रकाशे रसभेदाः निरूपिता, शान्तोऽपि रसः अनेन अङ्गीकृतः कविचन्द्रदत्तेन। सर्वेषां रसानां रमणीयानि उदाहरणानि दत्तानि सन्ति। अनन्तरं च सप्तमे प्रकाशे रसभासभावाभासौ निरूपितौ, किन्तु मया अलङ्कारकौस्तुभे यद्वैशिष्ट्यं रसाभासनिरूपणे दृष्टं गोपीनां कृष्णेन गोपीनां यः प्रेमा वर्तते कृष्णं प्रति, असौ रसाभासः सन्नपि कथं महारसायते इति विवेचनं यथा तेन कृतं तथा विवेचनम् अत्र न लभ्यते। किन्तु दण्डी तेन भावलक्षणे अनुसृतः और दण्डिनः
काव्यादर्शात् कारिकाः श्लोकाः वा उद्धृताः, किन्तु रुद्रटस्य काव्यालङ्कारादपि भावनिरूपणे अनेन कारिका उद्धृता इति विशदः विमर्शः विस्तृता च अधीतिः अस्य ज्ञायते। अत्रैव स्तवावली इति सोपज्ञस्य ग्रन्थस्यापि रमणीयं पद्यं स्तोत्रपरं संचारिणः भावस्य निरूपणे, विशेषतः अविहित भावस्य निरूपणे एतेन सोपज्ञं पद्यं प्रस्तुतम्। यं केचित् प्रकृतिं परां गुणमयीं, केचित् परं पुरुषं, सन्तः केऽप्युभयात्मकं तु परमब्रह्मेति सम्मेनिरे। किं ब्रूमो वयमत्र तस्य विभवं, किं कर्मरूपादिकं, यादृक्सोऽस्ति तथास्तु विश्वपतये, तस्मै नमः। दार्शनिकी चेतना स्फुरति अंतर्निहित रूपेण अस्य काव्य निर्माणे। गौडीय भक्ति संप्रदायस्यापि प्रतिच्छविः राराजते कविचन्द्रदत्तस्य चिन्तने। तथापि काव्यभेद निरूपणे मम्मट मनुसृत्यापि अन्यथा अनेन किमपि कृतम्। काव्यभेदेषु गुणीभूत व्यङ्ग्यं ध्वनिश्च इति द्विधा काव्यं व्यवस्थापितम्। उत्तम मध्यमादम भेदत्रयम् अनेन नैव तथा स्वीकृतम्। गुणीभूत व्यङ्ग्यं तत्र मध्यमा कोटिर्वर्तते इत्यपि अस्य अभिप्रायो न दृश्यते, किन्तु वाच्यादति चमत्कारी व्यङ्ग्ये तदुत्तमं ध्वनिः इति मम्मट भट्टम् अत्र अनुसरति। वाच्यार्थात् गुणीभूत व्यङ्ग्यमिति गुणीभूत व्यङ्ग्यं, किन्तु चमत्कारः अत्र स्वल्पः स्यात्। उत्तमे काव्ये इति उत्तम काव्यमिति व्यपदिष्टे मम्मट मतेन तत्र व्यङ्ग्यचमत्कार व्यङ्ग्यस्य सर्वातिशायि चमत्कारेण उत्तम काव्यत्वं स्यात् इत्यपि एतादृशः अभिप्रायः एतस्य न प्रतिभाति। आनन्दवर्धनेनापि एतादृशी भेद बुद्धिर्नैव क्वचित् प्रकटीकृता, यत् इदम् अधमं काव्यम्, इदं तु केवलं मध्यमं स्यादिति। गुणीभूत व्यङ्ग्येऽपि तथैव व्यङ्ग्यप्रवाहः भवेत् इति असौ ध्वन्यालोके क्वचित् अभिप्रैतिः। उदाहरणानि तु अष्टौ भेदाः गुणीभूत व्यङ्ग्यस्य तथैव स्वीकृताः। उदाहरणानि तथैव काव्यप्रकाशवत् दत्तानि सन्ति। क्वचित् नवीनानि उदाहरणानि सन्ति। कावेरी तीरवाणीरकुञ्जे शकुनि निस्वानान् शृण्वन्तीनां समस्तानि सीदन्त्यङ्गानि योषिताम् इति प्राकृतपद्यं यद् मम्मटेन काव्यप्रकाशे उद्धृतं, तस्य नवीनतया छायाम् अङ्गीकृत्य नवीनं पद्यम् अनेन निर्मितम्। कोलाहलं शृण्वन्ति ये सीदन्ति अङ्गानि इति पद्यं यत् तत्र प्राकृतगाथायाः प्रदत्तं मम्मटेन। अतएव स्वबुद्धिं निवेशयति, क्वचित् नवीनतामपि प्रादुर्भावयति कविचन्द्रदत्तः इति ग्रन्थस्यास्य संक्षेपेणैव परिचयम् अहं ददामि। विशिष्य तत्र शब्दालङ्काराणां निरूपणं यत् कृतम् अन्तिमे समुपलब्धे प्रकाशे, उपलब्धेषु प्रकाशेषु अन्तिमे उपलब्धे प्रकाशे, तत्र यमकालङ्कार विचारे बहु नवीनम् अनेन विचारितं। स्वकीयानि अत्यन्तं रमणीयानि यमकालङ्कार पद्यानि अत्र प्रस्तुतानि। यमकालङ्कार निबन्धने रचनायामपि असौ अतिशयते वेद्यचन्द्रदत्त कविः इति एतत् अध्ययनेन, एतस्य ग्रन्थस्य विशिष्य अन्तिम सम्प्राप्त प्रकाशस्य अध्ययनेन ज्ञातुं शक्यते। किं बहुना अस्मिन् ग्रन्थे कविचन्द्रदत्तस्य आचार्यत्वं, तस्य कवित्वं च उभयोः स्वर्णे सुगन्धिरिति न्यायेन समुन्मिषति। मणिकाञ्चन योगः आचार्यस्य आचार्यत्वस्य कवित्वस्य च ग्रन्थेऽस्मिन् दरीदृश्यते इति स्वकीयं वक्तव्यम् एतावदेव उक्त्वा अत्र संहरामि। किन्तु मया ग्रन्थोऽयं सम्पादकप्रवरस्य हरिदत्तशर्मणः दक्षिणहस्तात् स्वकीये दक्षिणहस्ते
यस्मिन् दिने स्वीकृतः तस्मिन्नेव दिने मया तैः सह ग्रन्थममुम् अधिकृत्य कथमस्य एतस्य ग्रन्थस्य उपलब्धिर्सञ्जाता इति विषयमधिकृत्य तैः सह वार्तालापः विहितः। प्रायशः अस्मिन्नेव सप्ताहे सितम्बर मासे तस्य वार्तालापस्य अत्यन्तमेव पञ्चनिमेषात्मकं यद्ध्वन्यङ्कनं वर्तते तां प्रस्तूय सर्वेभ्यः श्रोतृप्रवरेभ्यः दर्शकशिरोमणिभ्यश्च विदायं याचे। नमो नमः। ग्रन्थोऽयं पुनः अवलोकयितुं शक्यते। अस्य पृष्ठभागे मातृकात्रयस्य पृष्ठाः मुद्रिताः सन्ति। हाँ बोलिए। ग्रन्थस्यास्य सम्पादकाः आचार्यप्रवरा हरिदत्त शर्माणः साक्षात् संवस्थिताः सन्ति। ते स्वयमेव अस्माभिः अनुरुध्यन्ते यत् इयं या वर्तते काव्यचन्द्रिका एतस्याः कीदृशः प्रकाशः वर्तते चन्द्रिकायाः ते स्वयमेव स्वमुखारविन्दात् प्रकाशयन्तु काव्यचन्द्रिकायाः प्रासङ्गिकतां माहात्म्यम् अस्य ग्रन्थस्य महत्त्वं च ते स्वयमेव विशदयन्तु इति तान् अनुरुन्धे। हरिदत्त शर्मा महोदयाः। इयमस्ति कविचन्द्रकृता काव्यचन्द्रिका। अस्य मूलरूपेण पाण्डुलिपि मया फ्रांस् देशे यदा अहं UGC माध्यमेन इण्डो फ्रेञ्च् कल्चरल् एक्स्चेञ्ज् प्रोग्राम् इति अस्य योजना माध्यमेन या 1990तमे वर्षे तत् पेरिस् तस्य राजधानीं गतवान्। तदा बिब्लियोथेक् नेशनल् अस्य राष्ट्रीय पुस्तकालये यः पाण्डुलिपिसङ्ग्रहः वर्तते सेक्शन् तत्र प्रतिदिनं प्रायेण अहं तत्र गच्छामि स्म। एकस्मिन् दिने मया डेस्क्रिप्टिव् कैटलाग् माध्यमेन अस्य नाम दृष्टं, पुनश्च काव्यचन्द्रिका दर्शनं कृतं। परन्तु इयं पाण्डुलिपिः बङ्गलाभाषायां बङ्गलालिप्यामेव, संस्कृतभाषायां किन्तु बङ्गलालिप्याम् आसीत्। मया प्रार्थिता यत् निश्चितरूपेण इमां पाण्डुलिपिम् अहं वाञ्छामि। तैः उक्तं यत् भवन्तः गच्छन्तु स्वदेशं, वयं पश्चात् प्रेषयिष्यामः। तैः माइक्रोफिल्म् रूपेण एव पश्चात् प्रेषिताः। बङ्गालिप्याम् अहं तु बङ्गला न जानामि स्म, परन्तु शनैः शनैः नैकेषां जनानां साहचर्यात् अहं ज्ञातवान् कथं प्रथमं तस्य हार्ड् कापी रूपं प्राप्तं। पुनः यदा अहं थाई देशे अगच्छं तत्रापि किञ्चित् कार्यं बहूनि वर्षाणि भवद्भिः बहूनि वर्षाणि ग्रन्थममुम् अधिकृत्य कार्यं विहितं। परन्तु बहुकालानन्तरमपि कार्यं न सञ्जातं, यतोहि सम्पूर्णः ग्रन्थः बङ्गलालिप्याम् आसीत्। बहुकालानन्तरं प्रायेण 30 वर्षाणि परम् एकः रामकिशोरझा नाम गङ्गानाथ झा परिसरे केन्द्रीय संस्कृतविश्वविद्यालयस्य अनुधृते अस्मिन् आसीत्। सः सेवानिवृत्तः सञ्जातः। अहम् उक्तवान् यत् कथं सः पाण्डुलिपिविशेषज्ञः अस्ति और सः बङ्गलाभाषा विशेषज्ञः आसीत्। तर्हि तेन तस्य साहचर्यं तस्य साहाय्यं कृतं। परन्तु पश्चात् ज्ञातं यत् इण्डिया आफीस् लैब्ररी मध्ये तस्य एका प्रतिलिपिः वर्तते। तर्हि इण्डिया आफीस् लैब्ररी लण्डन् मध्ये वारं वारं द्विवर्षाणि यावत् सम्पर्कः कृतः, परन्तु बहुकालानन्तरं पुनश्च कैटलोगस् माध्यमेन तत्पश्चात् ज्ञातं
यस्य तृतीयापि पाण्डुलिपि वर्तते ऑक्सफोर्ड यूनिवर्सिटी मध्ये बॉडलियन लाइब्रेरी सर्वाः प्राप्ताः सर्वा पश्चात् प्राप्ता तर्हि तिसॄणां पाण्डुलिपीनाम् अत्र सङ्ग्रहः वर्तते तेषां तासां पाण्डुलिपीनां चित्रम् अत्र दृश्यते महान् प्रयासः भवति तदनन्तरम् अस्य प्रकाशनं काव्यचन्द्रिका प्रकाशिता प्रकाशितचन्द्रिका प्रकाशिता इयं तु वस्तुतः अत्यन्तमेव महनीयं कार्यं वर्तते महान् अध्यवसायः भवतां वर्तते सर्वथा संस्कृतजगतः महान् उपकारः तस्यास्य सम्प्रत्येव अस्य प्रकाशनं काव्यशास्त्रस्य इतिहासेऽपि अस्य ग्रन्थस्य अवश्यमेव अत्यन्तमेव महनीयम् अवदानं स्यात् तथापि पूर्णतया न प्राप्ता केचित् अंशाः ये पश्चात् अत्र वर्तन्ते अद्यावधि न प्राप्ता कथं साम्प्रतं भवद्भिः अनुग्रहीतोऽस्मि महान् उपकारः ग्रन्थमेवम् अमुं ग्रन्थम् अधीत्य चर्चाम् एतस्य विषये अवश्यं करिष्ये धन्यवादाः भूयो भूयो धन्यवादाः अयं ग्रन्थः मया